श्रूयते वा वैष्णवी? वैष्णवी श्रूयते वा? आं श्रूयते महोदय। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं करणं प्रोक्तं तस्मै पाणिनये नमः। येन धौतागितां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ शब्दानुशासनम्। अथ माहेश्वराणि सूत्राणि अ इ उन् लृक् ए ओं ऐ औच हयवरट् लण् यमगणनं जभै घडदश जबगडदश ख फ छ ठ त च ट त कपै शससर् हल् इति माहेश्वराणि सूत्राणि। अथ अष्टाध्यायी सूत्रपाठः। चतुर्थोऽध्यायः प्रथमः पादः। मनोर्जाता वंयतौ शुक् च मनोर्जाता वंयतौ शुक् च मनोर्जाता वंयतौ शुक् च अपत्यं पौत्र प्रभृति गोत्रम् अपत्यं पौत्र प्रभृति गोत्रम् अपत्यं पौत्र प्रभृति गोत्रम् जीवति तु वंश्ये युवा जीवति तु वंश्ये युवा जीवति तु वंश्ये युवा भ्रातरि च ज्यायसि भ्रातरि च ज्यायसि भ्रातरि च ज्यायसि वान्यस्मिन् सपिण्डे स्थविरतरे जीवति वान्यस्मिन् सपिण्डे स्थविरतरे जीवति वान्यस्मिन् सपिण्डे स्थविरतरे जीवति वृद्धस्य च पूजायां वृद्धस्य च पूजायां वृद्धस्य च पूजायां यूनश्च कुत्सायां यूनश्च कुत्सायां यूनश्च कुत्सायां जनपदशब्दात् क्षत्रियादि जनपदशब्दात् क्षत्रियादन् जनपदशब्दात् क्षत्रियादन् साल्वेयगान्धारिभ्यां च साल्वेयगान्धारिभ्यां च साल्वेयगान्धारिभ्यां च द्वै द्वैमगधकलिङ्गसूरमसादन् ज्ञैमगधकलिङ्गसूरमसादन् ज्ञैमगधकलिङ्गसूरमसादन् वृद्धेत् कोसलाजादाज्ञयन् वृद्धेत् कोसलाजादान्यं वृद्धेत् कोसलाजादान्यं कुरुनादिभ्योऽन्यः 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 साल्वावयवप्रत्यग्रथकलकूटाश्मकादि साल्वावयवप्रत्यग्रथकलकूटाश्मकादीन् साल्वावयवप्रत्यग्रथकलकूटाश्मकादीन् ते तद्राजाः ते तद्राजाः कम्बोजाल्लुक्
कंबोजाल्लुक कंबोजाल्लुक स्त्रियामवन्ति कुन्ति कुरुभ्यश्च स्त्रियामवन्ति कुन्ति कुरुभ्यश्च स्त्रियामवन्ति कुन्ति कुरुभ्यश्च अतश्च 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 न प्राच्यवर्गादियौधेयादिभ्यः न प्राच्यभर्गादियौधेयादिभ्यः न प्राच्यभर्गादियौधेयादिभ्यः ज्ञाब्द्विगोषिद्गौरादिवाहो दैवयज्ञयोर्द्व्यचोर्महाकुलान्मनोर्जातौ अष्टादश ज्ञाब्द्विगोषिद्गौरादिवाहो दैवयज्ञयोर्द्व्यचो महाकुलान्मनोर्जातौ अष्टादश ज्ञाब्द्विगोषिद्गौरादिवाहो दैवयज्ञयोर्द्व्यचो महाकुलान्मनोर्जातौ अष्टादश उत्तमम्। इति पाणिनीयसूत्रपाठे चतुर्थाध्याये प्रथमः पादः। अस्तु धन्यवादाः। धन्यवादः। ये केऽपि वक्तुम् इच्छन्ति कृपया हस्तं प्रसारयन्तु इति प्रार्थये। अनिता श्रीवात्सव, अनिता भगिनी। अनिता भगिनी Anita Bagini not able to unmute. Okay, let us see. Subha Krishnan. नमस्कारः महोदय। तृतीयाध्याये प्रथमपाद एकषष्टि सूत्रतः 30 सूत्राणि वदामि। अस्तु, आरम्भं करोतु। दीपजनबुधपूरितायिभ्योऽन्यतरस्याम् अजः कर्मकर्तरि तुहश्च न रुधः तपोनुतापे च चिण्भावकर्मणोः सार्वधातुके कर्तरिषप दिवादिभ्यश्यन् पाभ्राशभ्राशभ्रमुक्रमुक्लमुत्रसित्रुटिलशः यशोनुपसर्गात् संयसश्च स्वादिभ्यश्नुः श्रुवश्च अक्षोन्यतरस्यां तनूकरणे तक्षः तुदादिभ्यश्चः रुधादिभ्यश्नं तनादिकृङ्भ्य उः धिन्विकृण्यो रज क्रियादिभ्यश्ना स्तन्भुस्कुन्भुस्कुन्भुस्कुन्भ्यश्नुश्च हलश्नशानज्झौ छन्दसि शायजपि व्यत्ययो बहुलं लिङ्ग्याशिष्यं कर्मवत्कर्मणा तुल्यक्रियः तपस्तपः कर्म कस्यैव न दुहस्नुनमां यक्षिणौ कुशिरजोः प्राचांस्यन् परस्मैपदञ्च धातोः। तावदेव महोदय। धन्यवादाः। सौरभ गुप्ता। सौरभ जी। राम राम सर। तृतीय अध्याय द्वितीय पाद फ्रॉम वेरी फर्स्ट वन। ओके, स्टार्ट। कर्मण्यन् हवावामश्च आतोनुपसर्गे कः सुपिस्थः तुन्दशोकयोः परिम्रजापनुदोः प्रेदाज्ञः समीख्यः गापोष्टक हरतेरनुदमने च वयसि च आङ्गिताच्छीले अर्हः स्तम्भकर्णयोरमिजपोः शमिधातोः संज्ञायाम् अधिकरणे शेतेः चरेष्टः भिक्षासेनादायेषु च
पुरोग्रतोग्रेषु सर्तेः पूर्वे कर्तरि क्रियो हेतु ताच्छील्यान्युलोम्येषु दिवा विभा निशा प्रभा भास्करान्तानन्तादि बहुनान्दी लिपि लिपि बलि भक्ति कर्तृ चित्र क्षेत्र संख्या जंघा भाव हर्य तद्धनुर्षु कर्मणि भृतौ न शब्द श्लोक कलह गाथा वैर चाटु सूत्र मंत्र पदेषु स्तंभ शकृतोरिन् हरते धृतिनाथयोः पशौ फले ग्रहिरात्मं भरिश्च छन्दसि वनसन रक्षिमथाम् एजे खश नासिकास्तनयोर्ध्माधेटोः नाडी मुष्टयोश्च उदिकूले रुजिवहोः वहाभ्रेलिहः परिमाने पचः मितनखे च विद्वरुषोस्तुदः असूर्यललाटयोर्दृशितपोः उग्रं पश्येरं मदपानिन्धमाश्च प्रियवशे वदः खच द्विषत्परयोस्तापेः वाचि यमो व्रते पुः सर्वयोर्दारिसहोः। तादेव महोदय। धन्यवादाः। शंकर। नमस्ते गुरुजी। तृतीयाध्यायस्य प्रथमः पादः 1 to 41। ओके वदतु। प्रत्ययकारश्च आद्युदात्तश्च अनुदात्तौ स्वपितौ गुप्तज्ञद्भ्यः सन्न मान्वथदांशान्भ्यो दीर्घश्चाभ्यासस्य धातुः कर्मणः समानकर्तृकादिच्छायां वा सुपआनरम्यच साम्यच्च उपमानादाचार तत्कह्यन्तलोकश्च धृषादिभ्यो भव्यत्वैर्लोपश्च हलः लोहितादिनादयस्ताय क्रमणे कर्मणो रोमन्थतपोभ्यां वर्तितरोः शास्त्रोत्तमयामुद्गमने शब्दवैरकरः भ्रमण्ववेगेभ्यः करणे दुःखादिभ्यः कर्तृवेदनायां नमो वरिमश्चित्रगाह्यच पुच्छभाण्डधीवराणिग मिश्रश्लक्ष्णलवणव्रतवस्त्रहलकलकृततूष्णित धातोरे काचो हलाटे व्यासमभ्यां कौटिल्यैकतो उपसदाचार जगदभदः दशगृभ्य भागवर्णायां सत्यापपाशरूपपीणतोरश्लोकसेन रामचतुर्मवर्णतोर्णतोरादभ्याणित हेतुमतिच कण्वादिभ्यादिक गोपोधोगविच्छपणिघटभ्यायः हृदयेयं कवेर्निङ् आजातय आर्थयोत्येव तदाद्यन्ता धातवः यथा गोलल्लयटे प्रत्ययागाममन्त्रेति इजादेश्च कुर्मतो गच्छ तयाजातश्च विविधभ्योऽन्यतरस्य श्रीभगवान् श्लोच्च प्रयोज्य इदां कुर्वन्त्यन्यतरस्याम्। धन्यवादाः। इशु। न श्रूयते। इशु न श्रूयते। उमा आर। नमस्ते महोदय। श्रूयते किल? श्रूयते। तृतीयाध्यायस्य षष्ठीतम आरभ्य 80 पर्यन्तं महोदय। अस्तु। चिन्ते पदः
दीपजनबुधपूरितायिप्यायिभ्योऽन्यतरस्याम् अचकर्मकर्तरि दुहश्च न रुधः तपोनुतापे च चिन्भावकर्मणोः सार्वधातुके यक् कर्तरि शप् दिवादिभ्यश्यन् वा भ्राश भ्रमु क्रमुक्लमुत्रसित्रुटिलशः यशोनुपसर्गात् संयसश्च स्वादिभ्य श्नुः श्रुवसृच अक्षोन्यतरस्यां तनूकरणे तक्षः तुदादिभ्यशः रुदादिभ्यश्नं तनादिकृम्भ्य उहु धिन्विकृन्व्यो रच क्रयादिभ्यश्ना तावदेव महोदय। Hello, sir. Can you hear me? Sir, तृतीयाध्याये प्रथमपादः from 122. अमावास्यन्यतरस्यां छन्दसि निष्टर्क्य देवहूय प्रणीयोन्नीयोच्छिष्य मध्यस्थत्याध्वर्य कन्यकान्य देवयज्ञापृच्छ्य प्रतिशीश्व ब्रह्मभाध्य भाव्य स्थाव्योपच्छाय प्रिडानि. Sir, இதெல்லாம் கரெக்ட்டா இருந்ததா sir pronunciation? கரெக்ட்டா இருக்கு. Okay, I just wanted to check with you, sir. रिहलोर्ण्यत् ओरावश्यके आसुयुवपिरपिलपित्रपि समश्च आनय्यो नित्ये प्राणय्यो सम्मथौ पायसान्यनिखाय धाय मानहविर्निवास सामिधेनिषु क्रतौ सामिधेनीषु दीर्घार्थ. ओके सर. ओके पायसान्य निखाय धाय मानहविर पायसानाय. ओके पायसानाय निखाय धाय मानहविर्निवास सामिधेनीषु क्रतौ कुण्डपाय संचाय्यौ अग्नौ परिच्छायोपचाय समूह्याः अग्नौ परिच्छायोपचाय समूह्याः चित्याग्निचित्ये च नुल्त्रिचौ नन्दिग्रहिपचादिभ्योऽयुणिन्य च युगुपधज्ञाप्रीकिरक्कः आतश्चोपसर्गे पाघ्राध्माधेश्द्रशः ओके पाघ्राध्माधेदृशः ओ गॉड पाघ्राध्माधेदृशः சரியா இருக்கா சார்? ओके अनुपसर्गा लिंप विंत धारि पारि वेद्युते चेति साधि साहिभ्यश्च ददाति दधाध्योर्विभाषा ज्वलति कसन्तेभ्योणः ज्वलिति कसन्तेभ्योणः. சார் இந்த இது எனக்கு நாட் வெரி கம்ஃபர்டபிள் சார். 140 வரைக்கும் சொல்றேன். இது வந்து எனக்கு இன்னும் கொஞ்சம் பிராக்டிஸ் பண்ணணும் சார். Thank you so much. धन्यवाद. மத்தபடிக்கு சரியா இருந்ததா சார்? Do I need to kind of improve anything? Flow கொஞ்சம் flow improve பண்ணிக்கணும். Flow. எது? That means flow. अनुपसर्गा. Okay. Flow. That flow. Okay. Confident ஆ சொல்லணும். Flow ஆ confident ஆ சொல்லணும். Okay sir. That will let me kind of now just practice it. Okay. Thank you so much sir. धन्यवादः. स्वस्ति प्रजाभ्यः येनाक्षरसमां नायमधिगम्य महेश्वरात्
कृष्णं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः।